आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूधमुख्यं श्रीरामदूतं शिरसा नमामि। मकुटरत्नकान्तिमदिततमिस्रं श्रीरामदूतं शिरसा नमामि। अरुणोदयरुचिरावणकमलं श्रीरामदूतं शिरसा नमामि। स्वर्णपिङ्गलभास्वरनेत्रयुगलं श्रीरामदूतं शिरसा नमामि। चलितमकरकुण्डलगण्डभागं श्रीरामदूतं शिरसा नमामि। नवमणिमयरचनामज्जभागं श्रीरामदूतं शिरसा नमामि। तरुणरुचिरसुभतरवरहारं श्रीरामदूतं शिरसा नमामि। समलङ्कृतदिव्यस्वर्णोपवीतं श्रीरामदूतं शिरसा नमामि। कटितटविलसितकाञ्चनचेलं श्रीरामदूतं शिरसा नमामि। मञ्जुमञ्जीरमहितपदाब्जं श्रीरामदूतं शिरसा नमामि। दिनमणिशतनिभदिव्यप्रकाशं श्रीरामदूतं शिरसा नमामि। सकलसद्गुणवृन्दपारपयोधिं श्रीरामदूतं शिरसा नमामि। दासमुकाम्बोजदशशतभानुं श्रीरामदूतं शिरसा नमामि। वाल्मीकिकृतकाव्यवरसरोहंसं श्रीरामदूतं शिरसा नमामि। श्रितजनकुवलयसीतमयूखं श्रीरामदूतं शिरसा नमामि। रामलावण्याभ्ररागमयूरं श्रीरामदूतं शिरसा नमामि। रामचन्द्रपदराजीमधुपं श्रीरामदूतं शिरसा नमामि। तरुणायतदोस्तम्भगम्भीरं श्रीरामदूतं शिरसा नमामि। सुग्रीव श्रीरामसन्धानहेतुं श्रीरामदूतं शिरसा नमामि। सुग्रीववेदिक श्रीरामवृत्तान्तं श्रीरामदूतं शिरसा नमामि। अग्निसाक्षीकृत अर्कजरामं श्रीरामदूतं शिरसा नमामि। श्रीरामार्पितसीताभूषं श्रीरामदूतं शिरसा नमामि। श्रीरामसुग्रीवसख्योल्लासं श्रीरामदूतं शिरसा नमामि। वालिवदोपायवरमृदुवाक्यं श्रीरामदूतं शिरसा नमामि। सुग्रीवपट्टाभिषेकप्रवीणं श्रीरामदूतं शिरसा नमामि। वानरसेना समाहूतधीरं श्रीरामदूतं शिरसा नमामि। सकलदेशानीतशाखामृगालिं श्रीरामदूतं शिरसा नमामि। रामचन्द्रदत्तरमणीयभूषं श्रीरामदूतं शिरसा नमामि। स्वयं प्रभादत्तसुफलातिभोज्यं श्रीरामदूतं शिरसा नमामि। जाम्बवदुद्बुद्धस्वप्रतापाग्निं श्रीरामदूतं शिरसा नमामि। सागरोल्लङ्घनसम्पूर्णकायं श्रीरामदूतं शिरसा नमामि। अब्धिमज्जमैनाकाचलपूज्यं श्रीरामदूतं शिरसा नमामि। सुरसमायाध्वान्तसूर्यप्रकाशं श्रीरामदूतं शिरसा नमामि। कपटछायाग्रहकालस्वरूपं श्रीरामदूतं शिरसा नमामि। दिव्यवेगगोष्पादीकृतजलधिं श्रीरामदूतं शिरसा नमामि। सुवेलासिकराग्रमव्यक्तरूपं श्रीरामदूतं शिरसा नमामि। भञ्जितलङ्किनी वरमुष्टिघातं श्रीरामदूतं शिरसा नमामि। लङ्कावरोधनिःशङ्कितहृदयं श्रीरामदूतं शिरसा नमामि। सीतान्वेषणचिन्तानिमग्नं श्रीरामदूतं शिरसा नमामि। वायुप्रेरितवरवनगमनं श्रीरामदूतं शिरसा नमामि। सीतादर्शनचिन्तानिमग्नं श्रीरामदूतं शिरसा नमामि। वायुप्रेरितवरवनगमनं श्रीरामदूतं शिरसा नमामि। सीतादर्शनचिन्तापहरणं श्रीरामदूतं शिरसा नमामि। रावणदुर्वाक्यलक्षितकोपं श्रीरामदूतं शिरसा नमामि। सीतानिवेदितश्रीरामकुशलं श्रीरामदूतं शिरसा नमामि। रामकदामृतरसविर्भरात्मं श्रीरामदूतं शिरसा नमामि। पीताञ्जलिदत्तश्रीराममुद्रं श्रीरामदूतं शिरसा नमामि। वसुधात्मजादत्तवरशिरोभूषं श्रीरामदूतं शिरसा नमामि। हेलाविध्वस्तपालाशोकं श्रीरामदूतं शिरसा नमामि। धनुजनिवहवनदमनदवाग्निं श्रीरामदूतं शिरसा नमामि। वज्रायुधघोरवरकरवालं श्रीरामदूतं शिरसा नमामि। सप्तमन्त्रिसुतशलभकृशानुं श्रीरामदूतं शिरसा नमामि। जम्बुमालिवदचण्डप्रतापं श्रीरामदूतं शिरसा नमामि। अक्षकुमारसंहरणविचक्षं श्रीरामदूतं शिरसा नमामि। ब्रह्मास्त्रबन्धनब्रह्मवरदानं श्रीरामदूतं शिरसा नमामि। चतुरङ्गसैन्यचण्डस्वरूपं श्रीरामदूतं शिरसा नमामि। वालाग्निसन्दग्धवरलङ्कानगरं श्रीरामदूतं शिरसा नमामि। सीतानुग्रहशीतलवालं श्रीरामदूतं शिरसा नमामि। क्रुद्धराक्षसदत्तपृदुलवालाग्निं श्रीरामदूतं शिरसा नमामि। कपिदृक्चकोरसङ्गतचन्द्रबिम्बं श्रीरामदूतं शिरसा नमामि। मणिमयहारादिमञ्जुलवक्षं श्रीरामदूतं शिरसा नमामि। मधुवनमधुपानमत्तकपीन्द्रं श्रीरामदूतं शिरसा नमामि। कौसलेयकार्यकरणसमर्थं श्रीरामदूतं शिरसा नमामि। रामानिवेदितरामवृत्तान्तं श्रीरामदूतं शिरसा नमामि। वरविभीषणरक्षवाक्यनैपुण्यं श्रीरामदूतं शिरसा नमामि। कारुण्यरसयुक्तकमनीयहृदयं श्रीरामदूतं शिरसा नमामि। अब्धिबन्धनकार्य अमितोत्साहं श्रीरामदूतं शिरसा नमामि। प्रबलजलधिसेतुबन्धननिपुणं श्रीरामदूतं शिरसा नमामि। धूम्राक्षकम्पनत्रिशिरसंहारं श्रीरामदूतं शिरसा नमामि। रामानामाप्त्रेण राक्षसनाशं श्रीरामदूतं शिरसा नमामि। श्रीरामवेदितसीताचरितं श्रीरामदूतं शिरसा नमामि। रामरावणयुद्धराजतुरङ्गं श्रीरामदूतं शिरसा नमामि। मेघनादसैन्यमृत्युस्वरूपं श्रीरामदूतं शिरसा नमामि। रक्षेन्द्रजिद्युद्धलक्ष्मणतुरङ्गं श्रीरामदूतं शिरसा नमामि। लक्ष्मणमूर्छ संरक्षणहृदयं श्रीरामदूतं शिरसा नमामि। सञ्जीवाद्रिगमनसन्तोषस्वान्तं श्रीरामदूतं शिरसा नमामि। कालनेमिकृतगणमायायुक्तं श्रीरामदूतं शिरसा नमामि। मकरबन्दीकृतमहितपदाब्जं श्रीरामदूतं शिरसा नमामि। जानमालिनी शापदर्शितरूपं श्रीरामदूतं शिरसा नमामि। कालनेमिदनुजखण्डनधीरं श्रीरामदूतं शिरसा नमामि। गन्धर्वसैन्यसंक्षोभप्रतापं श्रीरामदूतं शिरसा नमामि। स्तबकीकृतद्रुतसञ्जीवाद्रिं श्रीरामदूतं शिरसा नमामि। भरतसम्बोधितव्रशमितबाणं श्रीरामदूतं शिरसा नमामि। माल्यवदादिमहोदधितरणं श्रीरामदूतं शिरसा नमामि। दिव्यमकरसदृशनिजजङ्गयुग्मं श्रीरामदूतं शिरसा नमामि। सौमित्रिसम्मोहजलदसमीरं श्रीरामदूतं शिरसा नमामि। अब्जिमज्जमदितराक्षसजालं श्रीरामदूतं शिरसा नमामि। स्थूलजङ्गासुरतुमुलसंहरणं श्रीरामदूतं शिरसा नमामि। पाताललङ्काप्रवेशितधीरं श्रीरामदूतं शिरसा नमामि। दोर्दण्डीकृतमित्रधैर्यप्रतापं श्रीरामदूतं शिरसा नमामि। भिन्नतुलायन्त्रभीमस्वरूपं श्रीरामदूतं शिरसा नमामि। बलराक्षसकोटिभञ्जितसत्त्वं श्रीरामदूतं शिरसा नमामि। श्रुतिवाक्यश्रवणसन्तोषितस्वान्तं श्रीरामदूतं शिरसा नमामि। मैरावणसैन्यमर्दितशूरं श्रीरामदूतं शिरसा नमामि। रामलक्ष्मणपूर्वलङ्काभिगमनं श्रीरामदूतं शिरसा नमामि। सकलवानरस्तुतिसन्तोषहृदयं श्रीरामदूतं शिरसा नमामि। प्रबलमूलबलप्रलयकालाग्निं श्रीरामदूतं शिरसा नमामि। दशकण्ठकण्ठविलुण्ठनदीक्षं श्रीरामदूतं शिरसा नमामि। पुष्पकादिरूढपृथ्वीशसहितं श्रीरामदूतं शिरसा नमामि। साकेतपुरवाससबलसंयुक्तं श्रीरामदूतं शिरसा नमामि। भक्तपापतिमिरभास्कररूपं श्रीरामदूतं शिरसा नमामि। शतकण्ठवधोपायचातुर्ययुक्तं श्रीरामदूतं शिरसा नमामि। एकैकराक्षसस्वैक्यैकरूपं श्रीरामदूतं शिरसा नमामि। श्रीरामपट्टाभिषेकोत्साहं श्रीरामदूतं शिरसा नमामि। अश्वमेधयाग अमितोत्साहं श्रीरामदूतं शिरसा नमामि। विलसितहारशोभितकम्बुकण्ठं श्रीरामदूतं शिरसा नमामि। राक्षससैन्याजिभयदस्वरूपं श्रीरामदूतं शिरसा नमामि। ब्रह्मतेजोयुतवरपालभागं श्रीरामदूतं शिरसा नमामि। ऊर्ध्वपुण्ड्रशोभितोरुललाटं श्रीरामदूतं शिरसा नमामि। बोधितकपिवर्यपूर्णस्वरूपं श्रीरामदूतं शिरसा नमामि। टङ्कारोच्चाटितडाकिनी सैन्यं श्रीरामदूतं शिरसा नमामि। चलितवालसंवेष्टितकायं श्रीरामदूतं शिरसा नमामि। श्रीकाकुलेशाश्रितमन्दारं श्रीरामदूतं शिरसा नमामि। भक्तजनकाङ्क्षमुक्तिनिदानं श्रीरामदूतं शिरसा नमामि। लीलाविनोदितदानस्वरूपं श्रीरामदूतं शिरसा नमामि। परिपालितभक्तसङ्गसङ्कल्पं श्रीरामदूतं शिरसा नमामि। बुधजनवेदितपूर्णस्वरूपं श्रीरामदूतं शिरसा नमामि। मोहनगणपदमुत्तिविनिवासं श्रीरामदूतं शिरसा नमामि। भद्राचलरामभद्रसमेतं श्रीरामदूतं शिरसा नमामि। वरसुन्दरराम दासानुपालं श्रीरामदूतं शिरसा नमामि। मङ्गलमञ्जनामारुतपुत्रं श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि।